सिंदूरारुण विग्रहां त्रिनयनां माणिक्य मौलिस्फुरतारा नायक शेखरां स्मित मुखीं आपीन वक्षोरुहां पाणिभ्यामणिपूर्ण रत्न चषकं तत्तोत्तरं बिभ्रतीं सौम्यां रत्न घटस्थरक्त चरणां ध्याये परामंबिकां। ह्रीं श्रीं श्रीमात्रे नमः। ह्रीं श्रीं श्रीमहाराज्ञे नमः। ह्रीं श्रीं श्रीमत्सिंहासनेश्वर्यै नमः। ह्रीं श्रीं चिदग्निकुण्डसम्भूतायै नमः। ह्रीं श्रीं देवकार्दसमुद्धृतायै नमः। ह्रीं श्रीं उद्यद्भानुसहस्राभायै नमः। ह्रीं श्रीं चतुर्बाहुसमन्वितायै नमः। ह्रीं श्रीं रागस्वरूपपाशाढ्यायै नमः। ह्रीं श्रीं क्रोधाकाराङ्कुशोज्ज्वलायै नमः। ह्रीं श्रीं मनोरूपेक्षुकोदण्डायै नमः। ह्रीं श्रीं पञ्चतन्मात्रसायिकायै नमः। ह्रीं श्रीं निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डलायै नमः। ह्रीं श्रीं चम्पकाशोकपुन्नागसौगन्धिकलशत्कचायै नमः। ह्रीं श्रीं कुरुविन्दमणिश्रेणीकनत्कोटीरमण्डितायै नमः। ह्रीं श्रीमष्टमीचन्द्रविभ्राजदलिकस्थलशोभितायै नमः। ह्रीं श्रीं मुखचन्द्रकलङ्काभमृगनाभिविशेषकायै नमः। ह्रीं श्रीं वदनस्मरमाङ्गल्यगृहतोरणचिल्लिकायै नमः। ह्रीं श्रीं वक्त्रलक्ष्मीपरीवाहचलन्मीनाभलोचनायै नमः। ह्रीं श्रीं नवचम्पकपुष्पाभनासादण्डविराजितायै नमः। ह्रीं श्रीं ताराकान्तिधरस्कारिनासाभरणभासुरायै नमः। ह्रीं श्रीं कदम्बमञ्जरीक्लुप्तकर्णपूरमनोहरायै नमः। ह्रीं श्रीं ताटङ्गयुगलीभूततपनोडुपमण्डलायै नमः। ह्रीं श्रीं पद्मरागशिलादर्शपरिभाविकपोलभुवे नमः। ह्रीं श्रीं नवविद्रुमबिम्बश्रीर्निक्काररतनच्छदायै नमः। ह्रीं श्रीं शुद्धविद्याङ्कुराकारद्विजपङ्क्तिद्वयोज्ज्वलायै नमः। ह्रीं श्रीं कर्पूरवीटिकामोदसमाकर्षदिगन्तरायै नमः। ह्रीं श्रीं निजसल्लापमाधुर्यविनिर्भक्षदकच्छप्त्यै नमः। ह्रीं श्रीं मन्दस्मितप्रभापूरमज्जत्कामेशमानसायै नमः। ह्रीं श्रीमानाकलदसादृश्यचिबुकश्रीविराजितायै नमः। ह्रीं श्रीं कामेशबद्धमाङ्गल्यसूत्रशोभितकन्धरायै नमः। ह्रीं श्रीं कनकाङ्गतकेयूरकमनीयभुजान्वितायै नमः। ह्रीं श्रीं रत्नग्रैवेयचिन्ताकलोलमुक्ताफलान्वितायै नमः। ह्रीं श्रीं कामेश्वरप्रेमरत्नमणिप्रतिपणस्तन्ये नमः। ह्रीं श्रीं नाभ्यालबालरोमाललताफलकुचद्वये नमः।
ह्रीं श्रीं लक्षरो मलता धारका समुन्नेय मध्यमायै नमः। ह्रीं श्रीं स्तनभारदलन्मध्यपट्टबन्धवलित्रयायै नमः। ह्रीं श्रीं अरुणारुणकौसुम्भवस्त्रभास्वत्कटीतट्यै नमः। ह्रीं श्रीं रत्नकिङ्किणिकारम्यरशनादामभूषितायै नमः। ह्रीं श्रीं कामेशज्ञातसौभाग्यमार्दवोरुद्वयान्वितायै नमः। ह्रीं श्रीं माणिक्यमकुटाकारजानुद्वयविराजितायै नमः। ह्रीं श्रीमिन्द्रगोपपरिक्षिप्तस्मरतूणाभजङ्घिकायै नमः। ह्रीं श्रीं गूढगुल्फायै नमः। ह्रीं श्रीं कूर्मपृष्ठजिष्णुप्रवदान्वितायै नमः। ह्रीं श्रीं नखदीधिसञ्छन्ननमज्जनतमोगुणायै नमः। ह्रीं श्रीं पदद्वयप्रभाजालपराकृतसरोरुहायै नमः। ह्रीं श्रीं सिन्ध्यानमणिमञ्जीरमण्डितश्रीपदाम्बुजायै नमः। ह्रीं श्रीं मरालीमन्दगमनायै नमः। ह्रीं श्रीं महालावण्यसेवधये नमः। ह्रीं श्रीं सर्वारुणायै नमः। ह्रीं श्रीं अनवद्याङ्गै नमः। ह्रीं श्रीं सर्वाभरणभूषितायै नमः। ह्रीं श्रीं शिवकामेश्वराङ्कस्थायै नमः। ह्रीं श्रीं शिवायै नमः। ह्रीं श्रीं स्वाधीनवल्लभायै नमः। ह्रीं श्रीं सुमेरुमध्यश्रृङ्गस्थायै नमः। ह्रीं श्रीं श्रीमन्नगरनायिकायै नमः। ह्रीं श्रीं चिन्तामणिगृहान्तस्थायै नमः। ह्रीं श्रीं पञ्चब्रह्मासनस्थितायै नमः। ह्रीं श्रीं महापद्माटवीसंस्थायै नमः। ह्रीं श्रीं कदम्बवनवासिन्यै नमः। ह्रीं श्रीं सुधासागरमध्यस्थायै नमः। ह्रीं श्रीं कामाक्ष्यै नमः। ह्रीं श्रीं कामदायिन्यै नमः। ह्रीं श्रीं देवर्षिगणसङ्घादस्तूयमानात्मवैभवायै नमः। ह्रीं श्रीं भण्डासुरवधोद्युक्तशक्तिसेनासमन्वितायै नमः। ह्रीं श्रीं सम्पत्करी समारूढसिन्धुरव्रजसेवितायै नमः। ह्रीं श्रीं अश्वारूढाधिष्ठिताश्वकोटिकोटिभिरावृतायै नमः। ह्रीं श्रीं चक्रराजरथारूढसर्वायुधपरिष्कृतायै नमः। ह्रीं श्रीं गेयचक्रधारूढमन्त्रिणी परिसेवितायै नमः। ह्रीं श्रीं गिरिचक्ररथारूढदण्डनाथा पुरस्कृतायै नमः। ह्रीं श्रीं ज्वालामालिनिकाक्षिप्तवह्निप्राकारमध्यगायै नमः। ह्रीं श्रीं भण्डसैन्यवधोद्युक्तशक्तिविक्रमहर्षितायै नमः। ह्रीं श्रीं नित्यापराक्रमाटोपनिरीक्षणसमुत्सुकायै नमः। ह्रीं श्रीं भण्डपुत्रवधोद्युक्तबालाविक्रमनन्दितायै नमः। ह्रीं श्रीं मन्त्रिण्यं बाबिरचिदभिषङ्गवधतोषितायै नमः। ह्रीं श्रीं विशुक्रप्राणहरणवाराही वीर्यनन्दितायै नमः। ह्रीं
श्रीं कामेश्वर मुखालोक कल्पित श्री गणेश्वराय नमः। ह्रीं श्रीं महागणेश निर्भिन्न विघ्न यंत्र प्रहर्षिताय नमः। ह्रीं श्रीं भंडासुरेन्द्र निर्मुक्त शस्त्र प्रत्यस्त्र वर्षिण्यै नमः। ह्रीं श्रीं करांगुलिनखोत्पन्न नारायण दशाकृत्यै नमः। ह्रीं श्रीं महापाशुपतास्त्राग्नि निर्दग्धासुर सैनिकायै नमः। ह्रीं श्रीं कामेश्वरास्त्र निर्दग्ध सभंडासुर शून्यकायै नमः। ह्रीं श्रीं ब्रह्मोपेन्द्र महेन्द्रादिदेव संस्तुत वैभवायै नमः। ह्रीं श्रीं हरनेत्राग्न संदग्ध काम संजीवनौषधी नमः। ह्रीं श्रीं श्रीमद्वाग्भवकूटेक स्वरूप मुख पंकजायै नमः। ह्रीं श्रीं कंठाधकटिपर्यंत मध्यकूट स्वरूपिण्यै नमः। ह्रीं श्रीं शक्तिकूटे तथापन्नकट्यधोभागधारिण्यै नमः। ह्रीं श्रीं मूलमन्त्रात्मिकायै नमः। ह्रीं श्रीं मूलकूटत्रयकलेबरायै नमः। ह्रीं श्रीं कुलामृतैकरसिकायै नमः। ह्रीं श्रीं कुलसंकेतपालिन्यै नमः। ह्रीं श्रीं कुलांगनायै नमः। ह्रीं श्रीं कुलान्तस्थायै नमः। ह्रीं श्रीं कौलिन्यै नमः। ह्रीं श्रीं कुलयोगिन्यै नमः। ह्रीं श्रीं अकुलायै नमः। ह्रीं श्रीं समयान्तस्थायै नमः। ह्रीं श्रीं समयाचारतत्परायै नमः। ह्रीं श्रीं मूलाधारैकनिलयायै नमः। ह्रीं श्रीं ब्रह्मग्रन्थिविभेदिन्यै नमः। ह्रीं श्रीं मणिपुरान्तरुविकायै नमः। ह्रीं श्रीं विष्णुग्रन्थिविभेदिन्यै नमः। ह्रीं श्रीं आज्ञाचक्रान्तरालस्थायै नमः। ह्रीं श्रीं रुद्रग्रन्थिविभेदिन्यै नमः। ह्रीं श्रीं सहस्राराम्बुजारूढायै नमः। ह्रीं श्रीं सुधासाराभिवर्षिण्यै नमः। ह्रीं श्रीं तटिल्लतासमरुच्चै नमः। ह्रीं श्रीं षट्चक्रोपरिसंस्थितायै नमः। ह्रीं श्रीं महाशक्त्यै नमः। ह्रीं श्रीं कुण्डलिन्यै नमः। ह्रीं श्रीं व्यसदन्तुतनीयस्यै नमः। ह्रीं श्रीं भवान्यै नमः। ह्रीं श्रीं भावनागम्यायै नमः। ह्रीं श्रीं भवारण्यकुठारिकायै नमः। ह्रीं श्रीं भद्रप्रियायै नमः। ह्रीं श्रीं भद्रमूर्तये नमः। ह्रीं श्रीं भक्तसौभाग्यदायिन्यै नमः। ह्रीं श्रीं भक्तिप्रियायै नमः। ह्रीं श्रीं भक्तिगम्यायै नमः। ह्रीं श्रीं भक्तिवश्यायै नमः। ह्रीं श्रीं भयापहायै नमः। ह्रीं श्रीं शाम्भव्यै नमः। ह्रीं श्रीं शारदाराध्यायै नमः। ह्रीं श्रीं सर्वाण्यै नमः।
ह्रीं श्रीं शर्मदायिन्यै नमः ह्रीं श्रीं शाङ्कर्यै नमः ह्रीं श्रीं श्रीकर्यै नमः ह्रीं श्रीं साध्वै नमः ह्रीं श्रीं शरच्चन्द्रनिभाननायै नमः ह्रीं श्रीं शातोदुर्ग्यै नमः ह्रीं श्रीं शान्तिमत्यै नमः ह्रीं श्रीं निराधारायै नमः ह्रीं श्रीं निरञ्जनायै नमः ह्रीं श्रीं निर्लेपायै नमः ह्रीं श्रीं निर्मलायै नमः ह्रीं श्रीं नित्यायै नमः ह्रीं श्रीं निराकारायै नमः ह्रीं श्रीं निराकुलायै नमः ह्रीं श्रीं निर्गुणायै नमः ह्रीं श्रीं निष्कलायै नमः ह्रीं श्रीं शान्तायै नमः ह्रीं श्रीं निष्कामायै नमः ह्रीं श्रीं निरुपप्लवायै नमः ह्रीं श्रीं नित्यमुक्तायै नमः ह्रीं श्रीं निर्विकारायै नमः ह्रीं श्रीं निष्प्रपञ्चायै नमः ह्रीं श्रीं निराश्रयायै नमः ह्रीं श्रीं नित्यशुद्धायै नमः ह्रीं श्रीं नित्यबुद्धायै नमः ह्रीं श्रीं निरवद्यायै नमः ह्रीं श्रीं निरन्तरायै नमः ह्रीं श्रीं निष्कारणायै नमः ह्रीं श्रीं निष्कलङ्कायै नमः ह्रीं श्रीं निरुपाधयै नमः ह्रीं श्रीं निरीश्वरायै नमः ह्रीं श्रीं नीरागायै नमः ह्रीं श्रीं रागमथन्यै नमः ह्रीं श्रीं निर्मदायै नमः ह्रीं श्रीं मदनाशिन्यै नमः ह्रीं श्रीं निश्चिन्तायै नमः ह्रीं श्रीं निरहङ्कारायै नमः ह्रीं श्रीं निर्मोहायै नमः ह्रीं श्रीं मोहनाशिन्यै नमः ह्रीं श्रीं निर्ममायै नमः ह्रीं श्रीं ममताहन्त्र्यै नमः ह्रीं श्रीं निष्पापायै नमः ह्रीं श्रीं पापनाशिन्यै नमः ह्रीं श्रीं निष्क्रोधायै नमः ह्रीं श्रीं क्रोधशमन्यै नमः ह्रीं श्रीं निर्लोभायै नमः ह्रीं श्रीं लोभनाशिन्यै नमः ह्रीं श्रीं निःसंशयायै नमः ह्रीं श्रीं संशयघ्न्यै नमः ह्रीं श्रीं निर्भवायै नमः ह्रीं श्रीं भवनाशिन्यै नमः ह्रीं श्रीं निर्विकल्पायै नमः ह्रीं श्रीं निराबाधायै नमः ह्रीं श्रीं निर्भेदायै नमः ह्रीं श्रीं भेदनाशिन्यै नमः ह्रीं श्रीं निर्नाशायै नमः ह्रीं श्रीं मृत्युमथन्यै नमः ह्रीं श्रीं निष्क्रियायै नमः ह्रीं श्रीं निष्परिग्रहायै नमः ह्रीं श्रीं निस्तुलायै नमः ह्रीं श्रीं नीलचिकुरायै नमः ह्रीं श्रीं निरपायायै नमः ह्रीं श्रीं निरत्ययायै नमः ह्रीं श्रीं दुर्लभायै नमः
ह्रीं श्रीं दुर्गमायै नमः ह्रीं श्रीं दुर्गायै नमः ह्रीं श्रीं दुःखहन्त्रे नमः ह्रीं श्रीं सुखप्रदायै नमः ह्रीं श्रीं दुष्टदूरायै नमः ह्रीं श्रीं दुराचारशमन्यै नमः ह्रीं श्रीं दोषवर्जितायै नमः ह्रीं श्रीं सर्वज्ञायै नमः ह्रीं श्रीं सान्द्रकरुणायै नमः ह्रीं श्रीं समानाधिकवर्जितायै नमः ह्रीं श्रीं सर्वशक्तिमय्यै नमः ह्रीं श्रीं सर्वमङ्गलायै नमः। ह्रीं श्रीं सद्गतिप्रदायै नमः ह्रीं श्रीं सर्वेश्वर्यै नमः ह्रीं श्रीं सर्वमय्यै नमः ह्रीं श्रीं सर्वमन्त्रस्वरूपिण्यै नमः ह्रीं श्रीं सर्वयन्त्रात्मिकायै नमः ह्रीं श्रीं सर्वतन्त्ररूपायै नमः ह्रीं श्रीं मनोन्मन्यै नमः ह्रीं श्रीं माहेश्वर्यै नमः ह्रीं श्रीं महादेव्यै नमः ह्रीं श्रीं महालक्ष्म्यै नमः ह्रीं श्रीं मृगप्रियायै नमः ह्रीं श्रीं महारूपायै नमः ह्रीं श्रीं महापूज्यायै नमः ह्रीं श्रीं महापातकनाशिन्यै नमः ह्रीं श्रीं महामायायै नमः ह्रीं श्रीं महासत्त्वायै नमः ह्रीं श्रीं महाशक्त्यै नमः ह्रीं श्रीं महारत्न्यै नमः ह्रीं श्रीं महाभोगायै नमः ह्रीं श्रीं महेश्वर्यायै नमः ह्रीं श्रीं महावीर्यायै नमः ह्रीं श्रीं महाबलायै नमः ह्रीं श्रीं महाबुद्ध्यै नमः ह्रीं श्रीं महासिद्ध्यै नमः ह्रीं श्रीं महायोगेश्वरेश्वर्यै नमः ह्रीं श्रीं महातन्त्रायै नमः ह्रीं श्रीं महामन्त्रायै नमः ह्रीं श्रीं महायन्त्रायै नमः ह्रीं श्रीं महासनायै नमः ह्रीं श्रीं महायोगक्रमाराध्यायै नमः ह्रीं श्रीं महाभैरवपूजितायै नमः ह्रीं श्रीं महेश्वरमहाकल्पमहाताण्डवसाक्षिण्यै नमः ह्रीं श्रीं महाकामेशमहर्ष्यै नमः ह्रीं श्रीं महात्रिपुरसुन्दर्यै नमः ह्रीं श्रीं चतुष्षष्ट्युपचाराढ्यायै नमः ह्रीं श्रीं चतुष्षष्टिकलामय्यै नमः ह्रीं श्रीं महाचतुष्षष्टिकोटियोगिनी गणसेवितायै नमः ह्रीं श्रीं मनविद्यायै नमः ह्रीं श्रीं चन्द्रविद्यायै नमः ह्रीं श्रीं चन्द्रमण्डलमध्यगायै नमः ह्रीं श्रीं चारुरूपायै नमः ह्रीं श्रीं चारुहासायै नमः ह्रीं श्रीं चारुचन्द्रकलाधरायै नमः
ह्रीं श्रीं चराचर जगन्नाथाय नमः ह्रीं श्रीं चक्रराजनिकेतनाय नमः ह्रीं श्रीं पार्वती नमः ह्रीं श्रीं पद्मनयनाय नमः ह्रीं श्रीं पद्मरागसमप्रभाय नमः ह्रीं श्रीं पञ्चप्रेतासदासीनाय नमः ह्रीं श्रीं पञ्चब्रह्मस्वरूपिण्यै नमः ह्रीं श्रीं चिन्मयै नमः ह्रीं श्रीं परमानन्दायै नमः ह्रीं श्रीं विज्ञानघनरूपिण्यै नमः ह्रीं श्रीं ध्यानध्यातृध्येयरूपायै नमः ह्रीं श्रीं धर्माधर्मविवर्जितायै नमः ह्रीं श्रीं विश्वरूपायै नमः ह्रीं श्रीं जागरिण्यै नमः ह्रीं श्रीं स्वपन्ते नमः ह्रीं श्रीं तेजसात्मिकायै नमः ह्रीं श्रीं सुप्तायै नमः ह्रीं श्रीं प्राज्ञात्मिकायै नमः ह्रीं श्रीं तुर्यायै नमः ह्रीं श्रीं सर्वावस्थाविवर्जितायै नमः ह्रीं श्रीं सृष्टिकर्त्रे नमः ह्रीं श्रीं ब्रह्मरूपायै नमः ह्रीं श्रीं गोत्रे नमः ह्रीं श्रीं गोविन्दरूपिण्यै नमः ह्रीं श्रीं संहारिण्यै नमः ह्रीं श्रीं रुद्ररूपायै नमः ह्रीं श्रीं तिरोधानकर्यै नमः ह्रीं श्रीं ईश्वर्यै नमः ह्रीं श्रीं सदाशिवायै नमः ह्रीं श्रीं अनुग्रहदायै नमः ह्रीं श्रीं पञ्चकृत्यपरायणायै नमः ह्रीं श्रीं भानुमण्डलमध्यस्थायै नमः ह्रीं श्रीं भैरव्यै नमः ह्रीं श्रीं भगमालिन्यै नमः ह्रीं श्रीं पद्मासनायै नमः ह्रीं श्रीं भगवत्यै नमः ह्रीं श्रीं पद्मनाभसहोदर्यै नमः ह्रीं श्रीं उन्मेषनिमिषोत्पन्नविपन्नभुवनावल्यै नमः ह्रीं श्रीं सहस्रशीर्षवदनायै नमः ह्रीं श्रीं सहस्राक्ष्यै नमः ह्रीं श्रीं सहस्रपदे नमः ह्रीं श्रीं आब्रह्मकीटजनन्यै नमः ह्रीं श्रीं वर्णाश्रमविधायिन्यै नमः ह्रीं श्रीं निजाज्ञारूपनिगमायै नमः ह्रीं श्रीं पुण्यापुण्यफलप्रदायै नमः ह्रीं श्रीं श्रुतिसीमन्तसिन्दूरीकृतपादाब्जधूलिकायै नमः ह्रीं श्रीं सकलागमसंयोगशुक्तिसम्पुटमौक्तिकायै नमः ह्रीं श्रीं पुरुषार्थप्रदायै नमः ह्रीं श्रीं पूर्णायै नमः ह्रीं श्रीं भोगिन्यै नमः ह्रीं श्रीं भुवनेश्वर्यै नमः ह्रीं श्रीं अम्बिकायै नमः ह्रीं श्रीं अनादिनिधनायै नमः ह्रीं श्रीं हरिब्रह्मेन्द्रसेवितायै नमः ह्रीं श्रीं नारायण्यै नमः ह्रीं श्रीं नादरूपायै नमः।
ह्रीं श्रीं नामरूप विवर्जिताये नमः। ह्रीं श्रीं ह्रीं कार्यै नमः। ह्रीं श्रीं ह्रीं मत्यै नमः। ह्रीं श्रीं हृद्यायै नमः। ह्रीं श्रीं हेयोपादेयवर्जितायै नमः। ह्रीं श्रीं राजराजार्चितायै नमः। ह्रीं श्रीं राज्ञ्यै नमः। ह्रीं श्रीं रम्यायै नमः। ह्रीं श्रीं राजीवलोचनायै नमः। ह्रीं श्रीं रञ्जन्यै नमः। ह्रीं श्रीं रमण्यै नमः। ह्रीं श्रीं रस्यायै नमः। ह्रीं श्रीं रणत्यङ्कणिमेखलायै नमः। ह्रीं श्रीं रमायै नमः। ह्रीं श्रीं राजेन्दुवदनायै नमः। ह्रीं श्रीं रतिरूपायै नमः। ह्रीं श्रीं रतिप्रियायै नमः। ह्रीं श्रीं रक्षाकर्त्र्यै नमः। ह्रीं श्रीं राक्षसज्ञै नमः। ह्रीं श्रीं रामायै नमः। ह्रीं श्रीं रमणलम्पटायै नमः। कुसुमप्रियायै नमः। ह्रीं श्रीं कल्याण्यै नमः। ह्रीं श्रीं जगतीकन्दायै नमः। ह्रीं श्रीं करुणारससागरायै नमः। ह्रीं श्रीं कलावत्यै नमः। ह्रीं श्रीं कलालापायै नमः। ह्रीं श्रीं कान्तायै नमः। ह्रीं श्रीं कादम्बरीप्रियायै नमः। ह्रीं श्रीं वरदायै नमः। ह्रीं श्रीं वामनयनायै नमः। ह्रीं श्रीं वारुणीमदविह्वलायै नमः। ह्रीं श्रीं विश्वाधिकायै नमः। ह्रीं श्रीं वेदवेद्यायै नमः। ह्रीं श्रीं विन्ध्याचलनिवासिन्यै नमः। ह्रीं श्रीं विधात्र्यै नमः। ह्रीं श्रीं वेदजनन्यै नमः। ह्रीं श्रीं विष्णुमायायै नमः। ह्रीं श्रीं विलासिन्यै नमः। ह्रीं श्रीं क्षेत्रस्वरूपायै नमः। ह्रीं श्रीं क्षेत्रेश्यै नमः। ह्रीं श्रीं क्षेत्रक्षेत्रज्ञपालिन्यै नमः। ह्रीं श्रीं क्षयवृद्धिविनिर्मुक्तायै नमः। ह्रीं श्रीं क्षेत्रपालसमर्चितायै नमः। ह्रीं श्रीं विजयायै नमः। ह्रीं श्रीं विमलायै नमः। ह्रीं श्रीं वन्द्यायै नमः। ह्रीं श्रीं वन्दोरुजनवत्सलायै नमः। ह्रीं श्रीं वाग्वदिन्यै नमः। ह्रीं श्रीं वामकेश्यै नमः। ह्रीं श्रीं वक्रिमण्डलवासिन्यै नमः। ह्रीं श्रीं भक्तिमत्कल्पलतिकायै नमः। ह्रीं श्रीं पशुपाशविमोचिन्यै नमः। ह्रीं
श्री संहृत शेष पाशिंडायै नमः ह्रीं श्रीं सदाचार प्रवर्तिकायै नमः ह्रीं श्रीं तापत्रयोग्य संतुप्त समाह्लादन चंद्रिकायै नमः ह्रीं श्रीं तरुण्यै नमः ह्रीं श्रीं तापसाराध्यायै नमः ह्रीं श्रीं तनुमध्यायै नमः ह्रीं श्रीं तमोपहायै नमः ह्रीं श्रीं चित्त्यै नमः ह्रीं श्रीं तत्त्वदलक्षार्थायै नमः ह्रीं श्रीं चिदेकरस्वरूपिण्यै नमः ह्रीं श्रीं स्वात्मानन्दलवीभूतब्रह्माद्यानन्दसन्तत्यै नमः ह्रीं श्रीं परायै नमः ह्रीं श्रीं प्रत्यक्षितिरूपायै नमः ह्रीं श्रीं पश्यन्त्यै नमः ह्रीं श्रीं परदेवतायै नमः ह्रीं श्रीं मध्यमायै नमः ह्रीं श्रीं वैखरीरूपायै नमः ह्रीं श्रीं भक्तमानसहंसिकायै नमः ह्रीं श्रीं कामेश्वरप्राणनाड्यै नमः ह्रीं श्रीं कृतज्ञायै नमः ह्रीं श्रीं कामपूजितायै नमः ह्रीं श्रीं शृङ्गाररससम्पूर्णायै नमः ह्रीं श्रीं जयायै नमः ह्रीं श्रीं जालन्धरस्थितायै नमः ह्रीं श्रीं ओड्यानपीठनिलयायै नमः ह्रीं श्रीं बिन्दुमण्डलवासिन्यै नमः ह्रीं श्रीं रहोयागक्रमाराध्यायै नमः ह्रीं श्रीं रहस्तर्पणदर्पितायै नमः ह्रीं श्रीं सद्यप्रसादिन्यै नमः ह्रीं श्रीं विश्वसाक्षिण्यै नमः ह्रीं श्रीं साक्षिवर्जितायै नमः ह्रीं श्रीं षडङ्गदेवतायुक्तायै नमः ह्रीं श्रीं षाड्पुण्यपरिपूरितायै नमः ह्रीं श्रीं नित्यक्लिन्नायै नमः ह्रीं श्रीं निरुपमायै नमः ह्रीं श्रीं निर्वाणसुखदायिन्यै नमः ह्रीं श्रीं नित्याषोडशकारूपायै नमः ह्रीं श्रीं श्रीकण्ठार्धशरीरिण्यै नमः ह्रीं श्रीं प्रभावत्यै नमः ह्रीं श्रीं प्रभारूपायै नमः ह्रीं श्रीं प्रसिद्धायै नमः ह्रीं श्रीं परमेश्वर्यै नमः ह्रीं श्रीं मूलप्रकृत्यै नमः ह्रीं श्रीं अव्यक्तायै नमः ह्रीं श्रीं व्यक्ताव्यक्तस्वरूपिण्यै नमः ह्रीं श्रीं व्यापिन्यै नमः ह्रीं श्रीं विविधाकारायै नमः ह्रीं श्रीं विद्याविद्यास्वरूपिण्यै नमः ह्रीं श्रीं महाकामेशनयनकुमुदाह्लादकौमुद्यै नमः ह्रीं श्रीं भक्तहार्दतमोभेदभानुमद्भानुसन्तत्यै नमः ह्रीं श्रीं शिवदूत्यै नमः
ह्रीं श्रीं शिवाराध्यायै नमः ह्रीं श्रीं शिवमूर्तये नमः ह्रीं श्रीं शिवङ्कर्यै नमः ह्रीं श्रीं शिवप्रियायै नमः ह्रीं श्रीं शिवपरायै नमः ह्रीं श्रीं शिष्टेष्टायै नमः ह्रीं श्रीं शिष्टपूजितायै नमः ह्रीं श्रीं अप्रमेयायै नमः ह्रीं श्रीं स्वप्रकाशायै नमः ह्रीं श्रीं मनोवाचाभगोचरायै नमः ह्रीं श्रीं चिच्छक्त्यै नमः ह्रीं श्रीं चेतनारूपायै नमः ह्रीं श्रीं जडशक्त्यै नमः ह्रीं श्रीं जडात्मिकायै नमः ह्रीं श्रीं गायत्र्यै नमः ह्रीं श्रीं व्याहृत्यै नमः ह्रीं श्रीं सन्ध्यायै नमः ह्रीं श्रीं ध्वजवृन्दनसेवितायै नमः ह्रीं श्रीं तत्त्वासनायै नमः ह्रीं श्रीं तस्मै नमः ह्रीं श्रीं तुभ्यं नमः ह्रीं श्रीं अय्यै नमः ह्रीं श्रीं पञ्चकोशान्तरस्थितायै नमः ह्रीं श्रीं निस्सीमहिम्ने नमः ह्रीं श्रीं नित्ययौवनायै नमः ह्रीं श्रीं मदशालिन्यै नमः ह्रीं श्रीं मदघूर्णितरक्ताक्षी नमः ह्रीं श्रीं मदपाटलकण्डभुवे नमः ह्रीं श्रीं चन्दनद्रवदिग्धाङ्गै नमः ह्रीं श्रीं चाम्पेयकुसुमप्रियायै नमः ह्रीं श्रीं कुशलायै नमः ह्रीं श्रीं कोमलाकारायै नमः ह्रीं श्रीं कुरुकुल्लायै नमः ह्रीं श्रीं कुलेश्वर्यै नमः ह्रीं श्रीं कुलकुण्डालयायै नमः ह्रीं श्रीं कौलमार्गतत्परसेवितायै नमः ह्रीं श्रीं कुमारगणनाथाम्बायै नमः ह्रीं श्रीं तुष्ट्यै नमः ह्रीं श्रीं पुष्ट्यै नमः ह्रीं श्रीं मत्यै नमः ह्रीं श्रीं धृत्यै नमः ह्रीं श्रीं शान्त्यै नमः ह्रीं श्रीं स्वस्तिमत्यै नमः ह्रीं श्रीं कान्त्यै नमः ह्रीं श्रीं नन्दिन्यै नमः ह्रीं श्रीं विघ्ननाशिन्यै नमः ह्रीं श्रीं तेजोवृत्त्यै नमः ह्रीं श्रीं त्रिनयनायै नमः ह्रीं श्रीं लोलाक्षीकामरूपिण्यै नमः ह्रीं श्रीं मालिन्यै नमः ह्रीं श्रीं हंसिन्यै नमः ह्रीं श्रीं मात्र्यै नमः ह्रीं श्रीं मलयोचलवासिन्यै नमः ह्रीं श्रीं सुमुख्यै नमः ह्रीं श्रीं नलिन्यै नमः ह्रीं श्रीं सुभ्रवे नमः ह्रीं श्रीं शोभनायै नमः ह्रीं श्रीं सुरनायिकायै नमः ह्रीं श्रीं कालकण्ठ्यै नमः ह्रीं श्रीं कान्तिमत्यै नमः ह्रीं श्रीं शोभिन्यै नमः ह्रीं श्रीं सूक्ष्मरूपिण्यै नमः ह्रीं श्रीं
श्रीं त्रिलोचनायै नमः ह्रीं श्रीं खड्वांगादिप्रहरणायै नमः ह्रीं श्रीं वदनेकसमन्वितायै नमः ह्रीं श्रीं पायसान्नप्रियायै नमः ह्रीं श्रीं स्वस्थायै नमः ह्रीं श्रीं पशुलोकभयङ्कर्यै नमः ह्रीं श्रीं अमृतादिमहाशक्तिसंवृतायै नमः ह्रीं श्रीं दाकिनीश्वर्यै नमः ह्रीं श्रीं अनाहताग्निनिलयायै नमः ह्रीं श्रीं श्यामाभायै नमः ह्रीं श्रीं वदनद्वयायै नमः ह्रीं श्रीं दंष्ट्रोज्ज्वलायै नमः ह्रीं श्रीं अक्षमालादिधरायै नमः ह्रीं श्रीं रुधिरसंस्थितायै नमः ह्रीं श्रीं कालरात्रादिशक्त्योघव्रतायै नमः ह्रीं श्रीं स्निग्धौदनप्रियायै नमः ह्रीं श्रीं महावीरेन्द्रवरदायै नमः ह्रीं श्रीं राकिन्यम्बास्वरूपिण्यै नमः ह्रीं श्रीं मणिपूराद्यनिलयायै नमः ह्रीं श्रीं वदनत्रयीसंवितायै नमः ह्रीं श्रीं वज्राधिकायुधोपेतायै नमः ह्रीं श्रीं रामर्द्यादिपरिवृतायै नमः ह्रीं श्रीं रक्तवर्णायै नमः ह्रीं श्रीं मांसनिष्ठायै नमः ह्रीं श्रीं गुणान्नप्रीतमानसायै नमः ह्रीं श्रीं समस्तभक्तसुखदायै नमः ह्रीं श्रीं लाकिन्यम्बास्वरूपिण्यै नमः ह्रीं श्रीं स्वाधिष्ठानां वजुगतायै नमः ह्रीं श्रीं चतुर्वक्त्र मनोहरायै नमः ह्रीं श्रीं शूलाद्यायुधसम्पन्नायै नमः ह्रीं श्रीं पीतवर्णायै नमः ह्रीं श्रीं अतिगर्वितायै नमः ह्रीं श्रीं मेदोनिष्ठायै नमः ह्रीं श्रीं मधुप्रीतायै नमः ह्रीं श्रीं वन्दिन्यादिसमन्वितायै नमः ह्रीं श्रीं दध्यन्नासक्तहृदयायै नमः ह्रीं श्रीं काकिनीरूपधारिण्यै नमः ह्रीं श्रीं मूलाधाराम्बुजारूढायै नमः ह्रीं श्रीं पञ्चवक्त्रायै नमः ह्रीं श्रीं अस्तिसंस्थितायै नमः ह्रीं श्रीं अङ्कुशादिप्रहरणायै नमः ह्रीं श्रीं वरदादिनिषेवितायै नमः ह्रीं श्रीं उद्बोधनासक्तचित्तायै नमः ह्रीं श्रीं साकिन्यम्बास्वरूपिण्यै नमः ह्रीं श्रीं आज्ञाचक्रार्जुनिलयायै नमः ह्रीं श्रीं शुक्लवर्णायै नमः ह्रीं श्रीं षडाननायै नमः ह्रीं श्रीं मज्जासंस्थायै नमः ह्रीं श्रीं हंसवती मुख्यशक्तिसमन्वितायै नमः ह्रीं श्रीं हरिद्रान्नैकडसिकायै नमः ह्रीं श्रीं हाकिनीरूपधारिण्यै नमः ह्रीं श्रीं सहस्रदलपद्मस्थायै नमः
ह्रीं श्रीं सर्ववर्णोपशोभितायै नमः ह्रीं श्रीं सर्वायुधधरायै नमः ह्रीं श्रीं शुक्लसंस्थितायै नमः ह्रीं श्रीं सर्वतोमुखै नमः ह्रीं श्रीं सर्वोदनप्रीतचित्तायै नमः ह्रीं श्रीं याकिन्यम्बास्वरूपिण्यै नमः ह्रीं श्रीं स्वाहा नमः ह्रीं श्रीं स्वधा नमः ह्रीं श्रीं अमृतै नमः ह्रीं श्रीं मेधायै नमः ह्रीं श्रीं श्रुत्यै नमः ह्रीं श्रीं स्मृत्यै नमः ह्रीं श्रीं अनुत्तमायै नमः ह्रीं श्रीं पुण्यकीर्त्यै नमः ह्रीं श्रीं पुण्यलभ्यायै नमः ह्रीं श्रीं पुण्यश्रवणकीर्तनायै नमः ह्रीं श्रीं पुलोमजार्चितायै नमः ह्रीं श्रीं बन्धमोचन्यै नमः ह्रीं श्रीं बर्बरालकायै नमः ह्रीं श्रीं विमर्शरूपिण्यै नमः ह्रीं श्रीं विद्यायै नमः ह्रीं श्रीं वियदादिजगत्पशुवे नमः ह्रीं श्रीं सर्वव्याधिप्रशमन्यै नमः ह्रीं श्रीं सर्वमृत्युनिवारिण्यै नमः ह्रीं श्रीं अग्रगण्यायै नमः ह्रीं श्रीं अचिन्त्यरूपायै नमः ह्रीं श्रीं कलिकल्मषनाशिन्यै नमः ह्रीं श्रीं कात्यायन्यै नमः ह्रीं श्रीं कालहन्त्र्यै नमः ह्रीं श्रीं कमलाक्षनिसेवितायै नमः ह्रीं श्रीं ताम्बूलपूरितमुख्यै नमः ह्रीं श्रीं दाडिमीकुसुमप्रभायै नमः ह्रीं श्रीं मृगाक्षी नमः ह्रीं श्रीं मोहिन्यै नमः ह्रीं श्रीं मुख्यायै नमः ह्रीं श्रीं मृडान्यै नमः ह्रीं श्रीं मित्ररूपिण्यै नमः ह्रीं श्रीं नित्यतृप्तायै नमः ह्रीं श्रीं भक्तनिधयै नमः ह्रीं श्रीं नियन्त्री नमः ह्रीं श्रीं निखिलेश्वर्यै नमः ह्रीं श्रीं मैत्र्यादिवासनालभ्यायै नमः ह्रीं श्रीं महाप्रलयसाक्षिण्यै नमः ह्रीं श्रीं पराशक्त्यै नमः ह्रीं श्रीं परानिष्ठायै नमः ह्रीं श्रीं प्रज्ञानघनरूपिण्यै नमः ह्रीं श्रीं माध्वीपानालसायै नमः ह्रीं श्रीं मत्तायै नमः ह्रीं श्रीं मातृकावर्णरूपिण्यै नमः ह्रीं श्रीं महाकैलासनिलयायै नमः ह्रीं श्रीं मृणालमृदुदुर्लतायै नमः ह्रीं श्रीं महनीयायै नमः ह्रीं श्रीं दयामूर्त्यै नमः ह्रीं श्रीं महासाम्राज्यशालिन्यै नमः ह्रीं श्रीं आत्मविद्यायै नमः ह्रीं श्रीं महाविद्यायै नमः ह्रीं श्रीं श्रीविद्यायै नमः
षोडशाक्षरी विद्यायै नमः। ह्रीं श्रीं त्रिकूटायै नमः। ह्रीं श्रीं कामकोटिकायै नमः। ह्रीं श्रीं कटाक्षकिङ्करी भूतकमलाकोटिसेवितायै नमः। ह्रीं श्रीं शिरस्थितायै नमः। ह्रीं श्रीं चन्द्रनिभायै नमः। ह्रीं श्रीं भालस्थायै नमः। ह्रीं श्रीं इन्द्रधनुष्प्रभायै नमः। ह्रीं श्रीं हृदयस्थायै नमः। ह्रीं श्रीं रविप्रख्यायै नमः। ह्रीं श्रीं त्रिकोणान्तरदीपिकायै नमः। ह्रीं श्रीं दाक्षायिण्यै नमः। ह्रीं श्रीं दैत्यहन्त्रे नमः। ह्रीं श्रीं दक्षयज्ञविनाशिन्यै नमः। ह्रीं श्रीं दरान्दोलितदीर्घाक्ष्यै नमः। ह्रीं श्रीं दरहासोज्ज्वलन्मुख्यै नमः। ह्रीं श्रीं गुरुमूर्तये नमः। ह्रीं श्रीं गुणनिधये नमः। ह्रीं श्रीं गोमात्रे नमः। ह्रीं श्रीं गुहजन्मभुवे नमः। ह्रीं श्रीं देवेश्यै नमः। ह्रीं श्रीं दण्डनीतिस्थायै नमः। ह्रीं श्रीं दहराकाशरूपिण्यै नमः। ह्रीं श्रीं प्रतिपन्मुखराकान्ततिथिमण्डलपूजितायै नमः। ह्रीं श्रीं कलात्मिकायै नमः। ह्रीं श्रीं कलानाथायै नमः। ह्रीं श्रीं काव्यालापविनोदिन्यै नमः। ह्रीं श्रीं सचामररमावाणी सव्यदक्षिणसेवितायै नमः। ह्रीं श्रीं आदिशक्त्यै नमः। ह्रीं श्रीं अमेयायै नमः। ह्रीं श्रीं आत्मने नमः। ह्रीं श्रीं परमायै नमः। ह्रीं श्रीं पावनाकृतये नमः। ह्रीं श्रीं अनेककोटिब्रह्माण्डजनन्यै नमः। ह्रीं श्रीं दिव्यविग्रहायै नमः। ह्रीं श्रीं क्लीं कार्यै नमः। ह्रीं श्रीं केवलायै नमः। ह्रीं श्रीं गुह्यायै नमः। ह्रीं श्रीं कैवल्यपददायिन्यै नमः। ह्रीं श्रीं त्रिपुरायै नमः। ह्रीं श्रीं त्रिजगद्वन्द्वायै नमः। ह्रीं श्रीं त्रिमूर्तये नमः। ह्रीं श्रीं त्रिदशेश्वर्यै नमः। ह्रीं श्रीं त्रिक्षर्यै नमः। ह्रीं श्रीं दिव्यगन्धाढ्यायै नमः। ह्रीं श्रीं सिन्दूरतिलकाञ्चितायै नमः। ह्रीं श्रीं उमायै नमः। ह्रीं श्रीं शैलेन्द्रतनयायै नमः। ह्रीं श्रीं गौर्यै नमः। ह्रीं श्रीं गन्धर्वसेवितायै नमः। ह्रीं श्रीं विश्वगर्भायै नमः। ह्रीं श्रीं स्वर्णगर्भायै नमः। ह्रीं श्रीं अवरदायै नमः। ह्रीं श्रीं वागधीश्वर्यै नमः।
ज्ञानगम्याये नमः ह्रीं श्रीं अपरिच्छेद्याये नमः ह्रीं श्रीं ज्ञानदाये नमः ह्रीं श्रीं ज्ञानविग्रहाये नमः ह्रीं श्रीं सर्ववेदान्तसंवेद्याये नमः ह्रीं श्रीं सत्यानन्दस्वरूपिण्ये नमः ह्रीं श्रीं लोपामुद्रार्चिताये नमः ह्रीं श्रीं लीलाकृतब्रह्माण्डमण्डलाये नमः ह्रीं श्रीं अदृश्याये नमः ह्रीं श्रीं दृश्यरहिताये नमः ह्रीं श्रीं विज्ञात्री नमः ह्रीं श्रीं वेद्यवर्जिताये नमः ह्रीं श्रीं योगिन्यै नमः ह्रीं श्रीं योगदाये नमः ह्रीं श्रीं योग्याये नमः ह्रीं श्रीं योगानन्दाये नमः ह्रीं श्रीं युगन्धराये नमः ह्रीं श्रीं इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति स्वरूपिण्ये नमः ह्रीं श्रीं सर्वाधाराये नमः ह्रीं श्रीं सुप्रतिष्ठाये नमः ह्रीं श्रीं सदसद्रूपधारिण्ये नमः ह्रीं श्रीं अष्टमूर्ते नमः ह्रीं श्रीं अजादित्रे नमः ह्रीं श्रीं लोकयात्राविधायिन्ये नमः ह्रीं श्रीं एकाकिन्ये नमः ह्रीं श्रीं भूमरूपाये नमः ह्रीं श्रीं निर्द्वैताये नमः ह्रीं श्रीं द्वैतवर्जिताये नमः ह्रीं श्रीं अन्नदाये नमः ह्रीं श्रीं वसुदाये नमः ह्रीं श्रीं वृद्धाये नमः ह्रीं श्रीं ब्रह्मात्मैक्यस्वरूपिण्ये नमः ह्रीं श्रीं बृहत्ते नमः ह्रीं श्रीं ब्राह्मणे नमः ह्रीं श्रीं ब्राह्मणे नमः ह्रीं श्रीं ब्रह्मानन्दाये नमः ह्रीं श्रीं बलिप्रियाये नमः ह्रीं श्रीं भाषारूपाये नमः ह्रीं श्रीं बृहत्सेनायै नमः ह्रीं श्रीं भावाभावविवर्जितायै नमः ह्रीं श्रीं सुखाराध्यायै नमः ह्रीं श्रीं शुभकर्यै नमः ह्रीं श्रीं शोभनासुलभागत्यै नमः ह्रीं श्रीं राजराजेश्वर्यै नमः ह्रीं श्रीं राज्यदायिन्यै नमः ह्रीं श्रीं राज्यवल्लभायै नमः ह्रीं श्रीं राजकृपायै नमः ह्रीं श्रीं राजपीठनिवेशधनजाश्रितायै नमः ह्रीं श्रीं राज्यलक्ष्मी नमः ह्रीं श्रीं कोशनाथायै नमः ह्रीं श्रीं चतुरङ्गबलेश्वर्यै नमः ह्रीं श्रीं साम्राज्यदायिन्यै नमः ह्रीं श्रीं सत्यसन्धायै नमः
ह्रीं श्रीं सागरमेखलायै नमः ह्रीं श्रीं दीक्षितायै नमः ह्रीं श्रीं दैत्यशमन्यै नमः ह्रीं श्रीं सर्वलोकवशङ्कर्यै नमः ह्रीं श्रीं सर्वार्थदात्र्यै नमः ह्रीं श्रीं सावित्र्यै नमः ह्रीं श्रीं सच्चिदानन्दरूपिण्यै नमः। ह्रीं श्रीं देशकालापरिच्छिन्नायै नमः ह्रीं श्रीं सर्वदायै नमः ह्रीं श्रीं सर्वमोहिन्यै नमः ह्रीं श्रीं सरस्वत्यै नमः ह्रीं श्रीं शास्त्रमय्यै नमः ह्रीं श्रीं गुहाम्बायै नमः ह्रीं श्रीं गुह्यरूपिण्यै नमः ह्रीं श्रीं सर्वोपाधिविनिर्मुक्तायै नमः ह्रीं श्रीं सदाशिवपतिव्रतायै नमः ह्रीं श्रीं सम्प्रदायेश्वर्यै नमः ह्रीं श्रीं साधुने नमः ह्रीं श्रीं यै नमः ह्रीं श्रीं गुरुमण्डलरूपिण्यै नमः ह्रीं श्रीं कुलोत्तीर्णायै नमः ह्रीं श्रीं भगाराध्यायै नमः ह्रीं श्रीं मायायै नमः ह्रीं श्रीं मधुमत्यै नमः ह्रीं श्रीं मह्यै नमः ह्रीं श्रीं गणाम्बायै नमः ह्रीं श्रीं गुह्यकाराध्यायै नमः ह्रीं श्रीं कोमलाङ्गै नमः ह्रीं श्रीं गुरुप्रियायै नमः ह्रीं श्रीं स्वतन्त्रायै नमः ह्रीं श्रीं सर्वतन्त्रेश्यै नमः ह्रीं श्रीं दक्षिणामूर्तिरूपिण्यै नमः ह्रीं श्रीं सनकादिसमाराध्यायै नमः ह्रीं श्रीं शिवज्ञानप्रदायिन्यै नमः ह्रीं श्रीं चित्कलायै नमः ह्रीं श्रीं आनन्दकलिकायै नमः ह्रीं श्रीं प्रेमरूपायै नमः ह्रीं श्रीं प्रियङ्कर्यै नमः ह्रीं श्रीं नामपारायणप्रीतायै नमः ह्रीं श्रीं नन्दिविद्यायै नमः ह्रीं श्रीं नटेश्वर्यै नमः ह्रीं श्रीं नित्याजगदधिष्ठानायै नमः ह्रीं श्रीं मुक्तिदायै नमः ह्रीं श्रीं मुक्तिरूपिण्यै नमः ह्रीं श्रीं लास्यप्रियायै नमः ह्रीं श्रीं लयकर्यै नमः ह्रीं श्रीं लज्जायै नमः ह्रीं श्रीं ब्रह्मादिवन्दितायै नमः ह्रीं श्रीं भवदवसुधावृष्टै नमः ह्रीं श्रीं पापारण्यगवानलायै नमः ह्रीं श्रीं दौर्भाग्यतूलवातूलायै नमः ह्रीं श्रीं चराध्वान्तरविप्रभायै नमः ह्रीं श्रीं भाग्याद्रिचन्द्रिकायै नमः ह्रीं
श्रीं भक्त चित्त के घना घनाये नमः। ह्रीं श्रीं भोग पर्वत दम्भोलये नमः। ह्रीं श्रीं मृत्युतर कुठारिकाये नमः। ह्रीं श्रीं महेश्वर्ये नमः। ह्रीं श्रीं महाकाले नमः। ह्रीं श्रीं महाग्रसाये नमः। ह्रीं श्रीं महाशनाये नमः। ह्रीं श्रीं अपर्णाये नमः। ह्रीं श्रीं चण्डिकाये नमः। ह्रीं श्रीं चण्डमुण्डासुरनिषूदिन्ये नमः। ह्रीं श्रीं क्षराक्षरात्मिकाये नमः। ह्रीं श्रीं सर्वलोकेश्ये नमः। ह्रीं श्रीं विश्वधारिण्ये नमः। ह्रीं श्रीं त्रिवर्गदात्रे नमः। ह्रीं श्रीं सुभगाये नमः। ह्रीं श्रीं त्र्यम्बकाये नमः। ह्रीं श्रीं त्रिगुणात्मिकाये नमः। ह्रीं श्रीं स्वर्गापवर्गदाये नमः। ह्रीं श्रीं शुद्धाये नमः। ह्रीं श्रीं जपापुष्पनिभाकृतये नमः। ह्रीं श्रीं ओजोवत्ये नमः। ह्रीं श्रीं द्युतिधराये नमः। ह्रीं श्रीं यज्ञरूपाये नमः। ह्रीं श्रीं प्रियव्रताये नमः। ह्रीं श्रीं दुराराध्याये नमः। ह्रीं श्रीं दुराधर्षाये नमः। ह्रीं श्रीं पाटलीकुसुमप्रियाये नमः। ह्रीं श्रीं महत्ये नमः। ह्रीं श्रीं मेरुनिलयाये नमः। ह्रीं श्रीं मन्दारकुसुमप्रियाये नमः। ह्रीं श्रीं वीराराध्याये नमः। ह्रीं श्रीं विराड्रूपाये नमः। ह्रीं श्रीं विरजसे नमः। ह्रीं श्रीं विश्वतोमुखे नमः। ह्रीं श्रीं प्रत्यग्रूपाये नमः। ह्रीं श्रीं पराकाशाये नमः। ह्रीं श्रीं प्राणदाये नमः। ह्रीं श्रीं प्राणरूपिण्ये नमः। ह्रीं श्रीं मार्ताण्डभैरवाराध्याये नमः। ह्रीं श्रीं मन्त्रिणी नस्तराज्यधुरे नमः। ह्रीं श्रीं त्रिपुरेश्ये नमः। ह्रीं श्रीं जयत्सेनाये नमः। ह्रीं श्रीं निस्त्रीगुण्याये नमः। ह्रीं श्रीं परापराये नमः। ह्रीं श्रीं सत्यज्ञानानन्दरूपाये नमः। ह्रीं श्रीं सामरस्यपरायणाये नमः। ह्रीं श्रीं कपर्दिन्ये नमः। ह्रीं श्रीं कलामालाये नमः। ह्रीं श्रीं कामदुघे नमः। ह्रीं श्रीं कामरूपिण्ये नमः। ह्रीं श्रीं कलानिधये नमः। ह्रीं श्रीं काव्यकलाये नमः। ह्रीं श्रीं रसज्ञाये नमः। ह्रीं श्रीं रसशेवधये नमः। ह्रीं श्रीं
पुष्टायै नमः ॐ श्रीं पुरातनायै नमः ॐ श्रीं पूज्यायै नमः ॐ श्रीं पुष्करायै नमः ॐ श्रीं पुष्करेक्षणायै नमः ॐ श्रीं परञ्ज्योतिषे नमः ॐ श्रीं परंधाम्ने नमः ॐ श्रीं परमाणवे नमः ॐ श्रीं परात्परायै नमः ॐ श्रीं पाशहस्तायै नमः ॐ श्रीं पाशहन्त्रे नमः ॐ श्रीं परमन्त्रविभेदिन्ये नमः ॐ श्रीं मूर्तायै नमः ॐ श्रीं अमूर्तायै नमः ॐ श्रीं अनित्यतृप्तायै नमः ॐ श्रीं मुनिमानसहंसिकायै नमः ॐ श्रीं सत्यव्रतायै नमः ॐ श्रीं सत्यरूपायै नमः ॐ श्रीं सर्वान्तर्यामिन्यै नमः ॐ श्रीं सत्यै नमः ॐ श्रीं ब्रह्माण्यै नमः ॐ श्रीं ब्रह्मणे नमः ॐ श्रीं जनन्यै नमः ॐ श्रीं बहुरूपायै नमः ॐ श्रीं बुधार्चितायै नमः ॐ श्रीं प्रसवित्र्यै नमः ॐ श्रीं प्रचण्डायै नमः ॐ श्रीं आज्ञायै नमः ॐ श्रीं प्रतिष्ठायै नमः ॐ श्रीं प्रकटाकृतयै नमः ॐ श्रीं प्राणेश्वर्यै नमः ॐ श्रीं प्राणदात्र्यै नमः ॐ श्रीं पञ्चाशत्पीठरूपिण्यै नमः ॐ श्रीं विशृङ्खलायै नमः ॐ श्रीं विवित्रस्थायै नमः ॐ श्रीं वीरमात्रे नमः ॐ श्रीं वियत्प्रसवे नमः ॐ श्रीं मुकुन्दायै नमः ॐ श्रीं मुक्तिनिलयायै नमः ॐ श्रीं मूलविग्रहरूपिण्यै नमः ॐ श्रीं भावज्ञायै नमः ॐ श्रीं भवरोगघ्ने नमः ॐ श्रीं भवचक्रप्रवर्तिन्यै नमः ॐ श्रीं छन्दसारायै नमः ॐ श्रीं शास्त्रसारायै नमः ॐ श्रीं मन्त्रसारायै नमः ॐ श्रीं तलोदर्ग्यै नमः ॐ श्रीं उदारकीर्तयै नमः ॐ श्रीं उद्दामवैभवायै नमः ॐ श्रीं वर्णरूपिण्यै नमः ॐ श्रीं जन्ममृत्युजरातप्तजनविश्रान्तिदायिन्यै नमः ॐ श्रीं सर्वोपनिषदुद्घुष्टायै नमः ॐ श्रीं शान्ततीतफलात्मिकायै नमः ॐ श्रीं गम्भीरायै नमः ॐ श्रीं गगनान्तस्थायै नमः ॐ श्रीं गर्वितायै नमः ॐ श्रीं गानलोलुपायै नमः ॐ श्रीं कल्पनारहितायै नमः ॐ श्रीं काष्ठायै नमः
तीं श्रीं अकांतायै नमः। तीं श्रीं कांतार्धविग्रहायै नमः। तीं श्रीं कार्यकारणनिर्मुक्तायै नमः। तीं श्रीं कामकेलितरंगितायै नमः। तीं श्रीं कनककनकताटंकायै नमः। तीं श्रीं लीलाविग्रहधारिण्यै नमः। तीं श्रीं अजायै नमः। तीं श्रीं क्षयविनिर्मुक्तायै नमः। तीं श्रीं मुग्धायै नमः। तीं श्रीं क्षिप्रप्रसादिन्यै नमः। तीं श्रीं अन्तर्मुखसमाराध्यायै नमः। तीं श्रीं बहिर्मुखसुदुर्लभायै नमः। तीं श्रीं त्रयै नमः। तीं श्रीं त्रिवर्गनिलयायै नमः। तीं श्रीं त्रिस्थायै नमः। तीं श्रीं त्रिपुरमालिन्यै नमः। तीं श्रीं निरामयायै नमः। तीं श्रीं निरालम्बायै नमः। तीं श्रीं स्वात्मारामायै नमः। तीं श्रीं सुधाश्रित्यै नमः। तीं श्रीं संसारपङ्कनिर्मग्नसमुद्धरणपण्डितायै नमः। तीं श्रीं यज्ञप्रियायै नमः। तीं श्रीं यज्ञकर्त्र्यै नमः। तीं श्रीं यजमानस्वरूपिण्यै नमः। तीं श्रीं धर्माधारायै नमः। तीं श्रीं धनाध्यक्षायै नमः। तीं श्रीं धनधान्यविवर्धिन्यै नमः। तीं श्रीं विप्रप्रियायै नमः। तीं श्रीं विप्ररूपायै नमः। तीं श्रीं विश्वभ्रमणकारिण्यै नमः। तीं श्रीं विश्वग्रासायै नमः। तीं श्रीं विद्रुमाभायै नमः। तीं श्रीं वैष्णव्यै नमः। तीं श्रीं विष्णुरूपिण्यै नमः। तीं श्रीं अयोनये नमः। तीं श्रीं योनिनिलयायै नमः। तीं श्रीं कूटस्थायै नमः। तीं श्रीं कुलरूपिण्यै नमः। तीं श्रीं वीरगोष्ठीप्रियायै नमः। तीं श्रीं वीरायै नमः। तीं श्रीं नैष्कर्म्यायै नमः। तीं श्रीं नादरूपिण्यै नमः। तीं श्रीं विज्ञानकलनायै नमः। तीं श्रीं कल्यायै नमः। तीं श्रीं विदग्धायै नमः। तीं श्रीं बैण्डवासनायै नमः। तीं श्रीं तत्त्वाधिकायै नमः। तीं श्रीं तत्त्वमय्यै नमः। तीं श्रीं तत्त्वमर्थस्वरूपिण्यै नमः। तीं श्रीं सामगानप्रियायै नमः। तीं श्रीं सौम्यायै नमः। तीं श्रीं सदाशिवकुटुम्बिन्यै नमः। तीं श्रीं सव्यापसव्यमार्गस्थायै नमः। तीं श्रीं सर्वापद्विनिवारिण्यै नमः।
ह्रीं श्रीं स्वस्थायै नमः ह्रीं श्रीं स्वभावमधुरायै नमः ह्रीं श्रीं धीरायै नमः ह्रीं श्रीं धीरसमर्चितायै नमः ह्रीं श्रीं चैतन्यार्घसमाराध्यायै नमः ह्रीं श्रीं चैतन्यकुसुमप्रियायै नमः ह्रीं श्रीं सदोदितायै नमः ह्रीं श्रीं सदातुष्टायै नमः ह्रीं श्रीं तरुणादित्यपाटलायै नमः ह्रीं श्रीं दक्षिणादक्षिणाराध्यायै नमः ह्रीं श्रीं दरस्मेरमुखाम्बुजायै नमः ह्रीं श्रीं कौलिनीकेवलायै नमः ह्रीं श्रीं अनर्घकैवल्यपददायिन्यै नमः ह्रीं श्रीं स्तोत्रप्रियायै नमः ह्रीं श्रीं स्तुतिमत्यै नमः ह्रीं श्रीं श्रुतिसंस्तुतवैभवायै नमः ह्रीं श्रीं मनस्विन्यै नमः ह्रीं श्रीं मानवत्यै नमः ह्रीं श्रीं महेश्यै नमः ह्रीं श्रीं मङ्गलाकृतये नमः ह्रीं श्रीं विश्वमात्रे नमः ह्रीं श्रीं जगद्धात्रे नमः ह्रीं श्रीं विशालाक्ष्यै नमः ह्रीं श्रीं विरागिण्यै नमः ह्रीं श्रीं प्रगल्भायै नमः ह्रीं श्रीं परमोदारायै नमः ह्रीं श्रीं परामोदायै नमः ह्रीं श्रीं मनोमय्यै नमः ह्रीं श्रीं व्योमकेश्यै नमः ह्रीं श्रीं विमानस्थायै नमः ह्रीं श्रीं वज्रिण्यै नमः ह्रीं श्रीं वामकेश्वर्यै नमः ह्रीं श्रीं पञ्चयज्ञप्रियायै नमः ह्रीं श्रीं पञ्चप्रेतमञ्चाधिशायिन्यै नमः ह्रीं श्रीं पञ्चम्यै नमः ह्रीं श्रीं पञ्चभूतेश्यै नमः ह्रीं श्रीं पञ्चसङ्ख्योपचारिण्यै नमः ह्रीं श्रीं शाश्वत्यै नमः ह्रीं श्रीं शाश्वतेश्वर्यायै नमः ह्रीं श्रीं शर्मदायै नमः ह्रीं श्रीं शम्भुमोहिन्यै नमः ह्रीं श्रीं धरायै नमः ह्रीं श्रीं धरसुतायै नमः ह्रीं श्रीं धन्यायै नमः ह्रीं श्रीं धर्मिण्यै नमः ह्रीं श्रीं धर्मवर्धिन्यै नमः ह्रीं श्रीं लोकातीतायै नमः ह्रीं श्रीं गुणातीतायै नमः ह्रीं श्रीं सर्वातीतायै नमः ह्रीं श्रीं क्षमात्मिकायै नमः ह्रीं श्रीं बन्धूककुसुमप्रख्यायै नमः ह्रीं श्रीं बालायै नमः ह्रीं श्रीं लीलाविनोदिन्यै नमः ह्रीं श्रीं सुमङ्गल्यै नमः ह्रीं श्रीं सुखकर्यै नमः
ह्रीं श्रीं सुवेशाढ्यायै नमः ह्रीं श्रीं सुवासिन्यै नमः ह्रीं श्रीं सुवासिन्यर्चनप्रीतायै नमः ह्रीं श्रीं माशोभनायै नमः ह्रीं श्रीं शुद्धमानसायै नमः ह्रीं श्रीं बिन्दुदर्पणसन्तुष्टायै नमः ह्रीं श्रीं पूर्वजायै नमः ह्रीं श्रीं त्रिपुराम्बिकायै नमः ह्रीं श्रीं दशमुद्रासमाराध्यायै नमः ह्रीं श्रीं त्रिपुराश्रीवशङ्कर्यै नमः ह्रीं श्रीं ज्ञानमुद्रायै नमः ह्रीं श्रीं ज्ञानगम्यायै नमः ह्रीं श्रीं ज्ञानज्ञेयस्वरूपिण्यै नमः ह्रीं श्रीं योनिमुद्रायै नमः ह्रीं श्रीं त्रिखण्डेश्यै नमः ह्रीं श्रीं त्रिगुणायै नमः ह्रीं श्रीं अम्बायै नमः ह्रीं श्रीं त्रिकोणगायै नमः ह्रीं श्रीं अनघायै नमः ह्रीं श्रीं अद्भुतचारित्रायै नमः ह्रीं श्रीं वाञ्छितार्थप्रदायिन्यै नमः ह्रीं श्रीं अभ्यासातिशयज्ञातायै नमः ह्रीं श्रीं षडद्वातीतरूपिण्यै नमः ह्रीं श्रीं अव्याजकरुणामूर्तये नमः ह्रीं श्रीं अज्ञानध्वान्तदीपिकायै नमः ह्रीं श्रीं आबालगोपविदितायै नमः ह्रीं श्रीं सर्वानुल्लङ्घ्यशासनायै नमः ह्रीं श्रीं श्रीचक्रराजनिलयायै नमः ह्रीं श्रीं श्रीमत्रिपुरसुन्दर्यै नमः ह्रीं श्रीं श्रीशिवायै नमः ह्रीं श्रीं शिवशक्तैक्यरूपिण्यै नमः ह्रीं श्रीं ललिताम्बिकायै नमः ॐ सिन्धूरारुणविग्रहां त्रिनेनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीं मापीनवक्षोरुहां पाणिभ्यामणिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत्परां अम्बिकाम्।